नमो अस्तु सर्पेभ्यो ये के च पृथिवी मनो ये अन्तरिक्षे ये दिवितेभ्यः सर्पेभ्यो नमः ये दोरोचने दिवो ये भासूर्यस्य रश्मिषु येषामप्सु सदः कृतं तेभ्यः सर्पेभ्यो नमः या इषवो यातु दानानां ये वा वनस्पति कुम्रनो ये वा बटेषु चेरते तेभ्यः सर्पेभ्यो नमः इदगुं सर्पेभ्यो हविरस्तु जुष्टम् आश्रेषा येषामनुयन्ति चेतः ये अन्तरिक्षं पृथिवीं क्षियन्ति तेन सर्पासो हवमागमिष्ठाः ये रोचने सूर्यस्यापि सर्पाः ये दिवं देवीमनुसञ्चरन्ति येषामाश्रेषा अनुयन्ति कामम् तेभ्यः सर्पेभ्यो मधुमज्जुहोमि निग्रश्वैरसमायुतैः कालैर्हरित्वमापन्नैः इन्द्राय हि सहस्रयुग अग्निर्विभ्राष्टिवसनः वायुष्वेदसि